तत्त्वमसि त्वमेव त्वमेव केवलं व्हिडिओ कर्तासि. दादा व्हिडिओ ऑन नाही केलं चालेल का? घ्या दीदी, कंटिन्यू करा. ओम ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाध्रात्तात् सर्वतोमां पाहि पाहि समन्तात् त्वं वाङ्मयत्वं चिन्मयः त्वम् आनन्दमयत्वं ब्रह्ममया त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सरोम् गणादिं पूर्वमुच् अनघा दीदी, तुमचा आवाज येत नाहीये. अनघा दीदी देशपांडे. निर्षुद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एक एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एक एकदन्तं चतुर्हस्तं पाशमकुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवैः जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। जय श्री कृष्ण। जय श्री कृष्ण दीदी. जय श्री कृष्ण गीता दादा. दीदी. जय श्री कृष्ण. घ्या दीदी. हाँ. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयाः त्वमानन्दमयस्त्वं ब्रह्ममयाः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वैः जगदिदं तत्त्वजायते सर्वैः जगदिदं त्वत्तस्तिष्ठति सर्वैः जगदिदं त्वयि लयमेष्यति सर्वैः जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वयि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं
ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादिन् तदनन्तरम् अनुस्वारपरतरः अर्थिं तुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषि निच्छ्रुत गायत्री छन्दः गणपते देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदये च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतैः च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दीदी। रेखा दीदी देशमुख, रेखा दीदी देशमुख, अनम्यूट रिक्वेस्ट किया दीदी। रेखा दीदी। हो बोलायला म्हणते दादा. जय हाँ श्री दीदी, कृष्ण. जय श्री। हा. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वामाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधरातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरास्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वजगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वं मनुस्वरूपं गकारं पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तरूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रुदञ्च वर्धञ्च हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपते नमः प्रथमपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। जय श्री कृष्ण दीदी। जय श्री कृष्ण। क्या आरती दीदी? हाँ। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम्
ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारं. पुढे घ्या ना दादा. अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्ममसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्ततिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारो स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यं त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः त्वं गुणत्रयात्. हा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेऽनुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं. ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः शैषा गणेशविद्या. गणकऋषिः निच्छ्रुत गायत्री छन्दः गणपतिर्देवता. ओम गं गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणं रदं च वरदं हस्तैः बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टाद्यौ प्रकृतेः पुरुषात् परम् एवं ध्यायति. दादा नेक्स्ट स्लाइड घाला. नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते स्तुलंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्ते नमो नमः. जय श्री कृष्ण दादा. जय श्री कृष्ण दीदी. ज्योत्सना दीदी. Oh. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमैष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं
नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसीतं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दीदी। जय श्री कृष्ण। मीना दीदी अनम्यूट कीजिए। हाँ प्रिया दी। जय श्री कृष्ण। हाँ जय श्री कृष्ण। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं भूतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधत्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं त्वं वाङ्मयस्त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगदिदं त्वत्तो जायते सर्वे जगदिदं त्वत्ततिष्ठति सर्वे जगदिदं त्वयि लयमेष्यति सर्वे जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत् तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्त्यरूपं बिन्दुरुत्तररूपं नादन्दानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषि निच्छ्रुत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्ते चतुर्हस्तं पाशं रदं च वर्धं हस्तै बिभ्राणं मूषगजं रक्तं लम्बोदर शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्तां रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च षष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यान्त्यो नित्यं स योगी योगिनां वरः नमो रापतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय कंताय विघ्ननाय शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दादा। जय श्री कृष्ण दीदी। रमाकांत दादा।
Ramakant Dada, unmute your request again. Ramakant Dada Kapre. Om Ganapat Om Namaste Ganapataye Tvam Pratyaksham Tattvamasi Tvam Kevalam Kartasi त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् वानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयस्त्वं नन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दोऽस्मि द्वितीयोऽस्मि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगदिदं तत्तो जायते सर्वे जगदिदं तत्तो तिष्ठति सर्वे जगदिदं तैर्गयमेष्यति सर्वे जगदिदं तै प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारवाङ्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थोऽस्मि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्वस्वरूपम् अनादिं पूर्वमूर्च्छाय वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धोऽनुलसितं तारेणोक्तम् एतत्त्वेन मनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरूपं नादः संधानं संहिता संधिः सैषा गणेशविद्या गणकृषिः निःसृत गायत्री छन्दः गणपतिर्देवता ओं गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्ते चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्ते मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पानिं देवे जगत्कारणमुच्यते अविर्भूतेन च सृष्टयादौ प्रकृते पुरुषात् पराम् एवं ध्यायन्ति यो नित्यं स योगी योगिनं वरः नमो व्रातपते नमो गणपते नमो प्रथमतते नमो लंबोदराय कदंताय विघ्ननाशिके शिव सुताय श्री वरद मूर्ते नमो नमः. रमाकांत दादा घेतायत का तुम्ही? हो घेतो. हा घ्या. ओम नमस्ते गणपतये. ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचाणवं शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयसं चिन्मयः त्वमानन्दमयसं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तो जायते सर्वै जगदं तत्त्वस्तिष्ठति सर्वै जगदं त्वयि लयमेष्यति सर्वै जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं
त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं वर्णादिं पुरमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रसीतं कारेण रुद्धम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गण गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पार्श्वं कुशधारणं हृदये च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पणं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातप्रतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। जय श्री कृष्ण दादा। जय श्री कृष्ण। क्या पुष्पलता दीदी? जय श्री कृष्ण भैया। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतुं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचा नमम् शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवोचोर्धात् अवधारात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्मोऽसि त्वं सच्चिदानन्दात् वित्तियोऽस्ति त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वं जायते सर्वं जगदिदं त्वं तिष्ठति सर्वं जगदिदं त्वं लयमेष्यति सर्वं जगदिदं त्वं प्रत्योति त्वं भूमिरापो नलो नीलो नभः त्वं चात्वरि वाक्यपदानि त्वं गुणात्रयातीतः त्वं देहात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनं ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मं भूर्भुवस्वरम्
गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्रम् एतत्तव मनुष्यरूपं गकार पूर्वरूपम् अकार मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धि सैषा गणेश विद्या गणकऋषिः निच्छुद गायत्री छन्दः गणपति देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिं प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रद्रं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं गन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं दैवै जगत्कारणमुच्युतम् आविर्भूतं च सृष्ट्याद् प्रकृतः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमः पातपतये नमः गणपतये नमः प्रमथपतये नमस्ते तु लंबोदराय एकदन्ताय विघ्ननाशिनो शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम गणपतये नमो। जय श्री कृष्ण जी। जय श्री कृष्ण। प्रीति जी। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसंधानं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निच्छ्रुत गायत्री छन्दः गणपतिर्देवता
ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तै चतुर्हस्तं पाशमकुशधारिणं रदैं च वर्तं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवैं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण। जय श्री कृष्ण दीदी। प्रीति दीदी तुम्हाला फास्ट घेता येते? जय श्री कृष्ण। प्रीति क्या दीदी भैया? फास्ट घेता येते का? जल्दी से लेने को आता है आपको? हाँ, ले लेती जी हूँ। जी जी। जी भैया। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्मिदं ब्रह्मासि त्वां साक्षात् आत्मासि नित्यम् एतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अपश्चातात् अपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वां वाङ्मयस्त्वां चिन्मयस्त्वाम् आनन्दमयस्त्वां ब्रह्ममयः त्वां सच्चिदानन्दाद्वितीयोऽसि त्वां प्रत्यक्षं ब्रह्मासि त्वां ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वो जायते सर्वै जगदिदं तत्त्व तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वां भूमिरापो नलो निलो नभः त्वां चत्वारि वाक्पदानि त्वां गुणत्यातीतः त्वां देहत्यातीतः त्वां कालत्यातीतः त्वां मूलाधारस्थितोऽसि नित्यं त्वां शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वां ब्रह्मा त्वां विष्णु त्वां रुद्रस्त्वां इन्द्रस्त्वां अग्निस्त्वां वायुस्त्वां सूर्यस्त्वां चन्द्रमास्त्वां ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण हृदम् एतत्तु मनुष्यरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार च अन्तरूपम् विन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सहिता गणेश विद्या गणकऋषि निश्चल गायत्री छन्द गणपति देवता ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदय च वरदं हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं वक्तानुकम्पिनं देवैः जगत्कारणमच्युतम् आविर्भूतैः च षष्ठादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्तेस्तु लंबोदरायैकदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्ते नमो नमः। श्री जय श्री गणेशाय कृष्ण। नमः। कृष्णा भैया। जय श्री कृष्ण। जय श्री। बहुत अच्छा हो।